इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः नरेन्द्रदत्त सेमवालः। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य राज्यसभायां सेवानिवृत्तभूतानां सांसदानां लोकतन्त्रे तेषां योगदानाय सराहनां कृतवान्। सर्वकारेण अद्य लोकसभायां यूपीए प्रशासन समये देशस्य विषमार्थिकस्थितेः रहस्योद्घाटितुं श्वेतपत्रम् आनीतमस्ति। केन्द्रीय गृहमन्त्री अमित शाहः देशस्य आन्तरिकसुरक्षां सुनिश्चेतुं म्यान्मारदेशस्य सीम्नः सम्पृक्तेषु पूर्वोत्तर राज्येषु जनसांख्यिकी संरचनाम् अप्रभावितं कर्तुं च भारत म्यान्मार देशयोः मध्ये मुक्त आवागमन व्यवस्थायाः समाप्ति घोषणां कृतवान् अस्ति। अपि च रिजर्व बैंकेन रेपो मिति इत्येतत् 6.5% मितं पूर्ववत् अपरिवर्तितं स्थापितमस्ति। प्रधानमन्त्री नरेन्द्र मोदी अद्य राज्यसभायां सेवानिवृत्तभूतानां सांसदानां लोकतन्त्रे तेषां योगदानाय सराहनां कृतवान्। इतः पूर्वं प्रधानमन्त्री नरेन्द्र मोदी अद्य कांग्रेस दलं लक्ष्यीकृत्य सांकेतिकप्रहारं कुर्वन् अकथयत् यत् सर्वकारं विरुध्य तेन आनीतं श्यामपत्रं तस्य सर्वकारस्य कृते अंजनसमं वर्तते। सः प्रोक्तवान् यत् तस्य सर्वकारः देशस्य विकासाय कार्याणि करिष्यति एव। ध्यानास्पदं वर्तते यत् अद्य राज्यसभायां येषां सदस्यानां कार्यकालं समाप्यते तेषां धन्यवादज्ञापन समारोहे श्री मोदी अवोचत् यत् विगतेषु 10 वर्षेषु देशेन नैकेषु क्षेत्रेषु प्रगति कृता अस्ति। येषां सदस्यानां कार्यकालं समाप्यते तेषु पूर्व प्रधानमन्त्री मनमोहन सिंहः अपि सम्मिलितः अस्ति। श्री मोदी डॉक्टर मनमोहन सिंहं प्रशंसयन् प्रोक्तवान् यत् तेन बहु योगदानं प्रदत्तमस्ति। श्री मोदी डॉक्टर मनमोहन सिंहं प्रशंसयन् प्रोक्तवान् यत् तेन लोकतन्त्र निर्माणे बहु योगदानं प्रदत्तमस्ति। प्रधानमन्त्री अकथयत् यत् डॉक्टर मनमोहन सिंहेन सदनस्य देशस्य च यथाविधं मार्गदर्शनं कृतमस्ति तत् सर्वदैव स्मरिष्यते। सदने प्रतिपक्ष दलस्य नेता मल्लिकार्जुन खड़गे प्रोक्तवान् यत् विधेयकानि त्वरया नैव पारितानि स्युः, तानि अधिकृत्य व्यापकी चर्चा भवितव्या एव। सः प्रोक्तवान् यत् स्वस्थ चर्चा संवादश्च लोकतन्त्राय परमावश्यकं वर्तते। राज्यसभायाः उपसभापतिः हरिवंशः सेवानिवृत्तभूतानां सांसदानां योगदानाय तेषां सराहनां कृतवान्। प्रोक्तवान् च यत् उच्च सदनस्य सदस्यता गौरवस्य विषयः अस्ति। केन्द्रीय स्वास्थ्य मंत्री डॉक्टर मनसुख मांडविया वर्तमान सर्वकारस्य उपलब्धीनाम् उल्लेखं कृतवान्। डीएमके दलस्य तिरुचि शिवा प्रोक्तवान् यत् एतैः सदस्यैः राज्यसभायाः कार्याचरणे स्वकीय अप्रतिमछाया अंकिता अस्ति। तृणमूल कांग्रेस दलस्य सुखेन्दु शेखर रॉयः, बीजू जनता दलस्य डॉक्टर सस्मित पात्रा, बीआरएस दलस्य डॉक्टर के केशवरावः, समाजवादी पार्टी दलस्य जया बच्चन चापि स्वकीयानुभवान् प्रकटितवन्तः। अस्मिन् वर्षे अप्रैल मासे कार्यकालवसानसूच्यां पूर्व प्रधानमन्त्री मनमोहन सिंहः, भाजपा दलस्य राष्ट्रियाध्यक्षः जगत प्रकाश नड्डा, केन्द्रीय मंत्री धर्मेन्द्र प्रधानः, अश्विनी वैष्णवः, भूपेन्द्र यादवः, पुरुषोत्तम रूपाला, मनसुख मांडविया, डॉक्टर एल मुरुगनः, राजीव चंद्रशेखरः च सम्मिलिताः सन्ति। सर्वकारेण अद्य लोकसभायां यूपीए प्रशासन समये देशस्य विषम आर्थिक स्थिते रहस्योद्घाटितुं श्वेतपत्रम् आनीतम् अस्ति। वित्तमन्त्री निर्मला सीतारमण श्वेतपत्रं सदसि प्रस्तुतवती। अस्मिन् श्वेतपत्रे उल्लिखितम् अस्ति यत् यदा 14-2000 प्रधानमन्त्रिणः नरेन्द्र मोदिनः सर्वकारः सत्तां प्राप्नोत् तदा देशस्य आर्थिक स्थिति विषम परिस्थितौ आसीत्। तदनन्तरं प्रधानमन्त्रिणः मोदिनः नेतृत्वे भारतीय अर्थव्यवस्था विगतेषु 10 वर्षेषु सुपथि समायाता। इतः पूर्वम् अद्य संसदः बहिः पत्रकारैः सह जाते संवादे केन्द्रीय मंत्री अर्जुन राम मेघवालः प्रोक्तवान् यत् कांग्रेस दलेन 14-2000 देशस्य या आर्थिकी स्थिति प्रकल्पिता आसीत् तस्याः चर्चा अत्यावश्यकी वर्तते। सः प्रोक्तवान् यत् श्वेतपत्रं केन्द्रीय वित्त मन्त्रिणा प्रस्तुतम् अन्तिम वित्त संकल्पना प्रपत्रस्य अंगमस्ति। नवदिल्ल्यां प्रपत्रं प्रस्तुवन्
दलाध्यक्षः मल्लिकार्जुन खड़गे सारोपं प्रोक्तवान् यत् वर्तमान सर्वकारः देशे अनाजीविका सदृशेषु प्रमुख विषयेषु चर्चां न करोति। स इदमपि प्रोक्तवान् यत् केन्द्रेण केरल, कर्णाटक, तेलंगाना प्रभृतिभिः भाजपा दलेतर राज्यैः सह भेदभावः क्रियते। भाजपा दलस्य वरिष्ठ नेता रविशंकर प्रसादः श्यामपत्रम् अधिकृत्य कांग्रेस दलं विरुध्य प्रहारं कृतवान्। सः प्रोक्तवान् यत् कांग्रेस नेतृत्व भूताः यूपीए सर्वकारस्य नीतयः अप्रासंगिकाः आसन्। तेषां कार्यकालावधौ देशस्य अर्थव्यवस्था शिथिलावस्थायाम् आसीत्। स संसदः बहिः पत्रकारान् अकथयत् यत् प्रधानमन्त्रिणः नरेन्द्र मोदिनः नेतृत्वे भारतं विश्वस्य बृहत्तमा पञ्चम अर्थव्यवस्था सञ्जाता अस्ति। श्री प्रसादः प्रोक्तवान् यत् यूपीए प्रशासनसमये मुद्रास्फीति 11% आसीत्, या वर्तमाने शासने न्यूना सञ्जाता अस्ति। संस्कृत वार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज़ ऑन AIR इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। केन्द्रीय गृहमन्त्री अमित शाहः भारत म्यांमार देशयोः मध्ये मुक्त आवागमन व्यवस्थायाः समाप्ति घोषणां कृतवान् अस्ति। देशस्य आन्तरिक सुरक्षां सुनिश्चेतुं म्यांमार देशस्य सीम्नः सम्पृक्तेषु पूर्वोत्तर राज्येषु जनसांख्यिकी संरचनाम् अप्रभावितं कर्तुं च एषः निर्णयः स्वीकृतः अस्ति। एकस्मिन् सार्वजनिक सन्देशपटले श्री शाहेन लिखितं यत् गृहमन्त्रालयः अस्यां प्रक्रियायां कार्यं करोति। सः प्रोक्तवान् यत् एषः पदक्षेपः राष्ट्रस्य सीमा सुरक्षायै प्रधानमन्त्रिणः नरेन्द्र मोदिनः प्रतिबद्धतां द्योतयति। 15 राज्येषु राज्यसभायाः 56 निर्वाचनासनेषु निर्वाचनमधिकृत्य अधिसूचना निर्गता अस्ति। निर्वाचनाय प्रत्याशिनां नामाङ्कनं फरवरी मासस्य 15 दिनाङ्कं यावत् चलिष्यति। अपि च मतदानं 27 दिनाङ्के भविष्यति। एतेषु उत्तरप्रदेशे 10, महाराष्ट्र बिहारयोः क्रमशः 6, पश्चिम बंगाल मध्य प्रदेशयोः क्रमशः 5, गुजरात कर्णाटकयोः क्रमशः 4, आंध्र प्रदेश, तेलंगाना, राजस्थान, ओडिशा राज्येषु 3, उत्तराखंड, छत्तीसगढ़, हरियाणा, हिमाचल प्रदेशेषु 1 च निर्वाचनासनानि सन्ति। प्रधानमन्त्री नरेन्द्र मोदी अद्य अपराह्नानन्तरं भारत मण्डपम् इत्यत्र श्रील प्रभुपादस्य 150तम्याः जयन्त्याः उपलक्ष्ये कार्यक्रमं सम्बोधयिष्यति। श्री मोदी आध्यात्मिक गुरोः श्रील प्रभुपादस्य सम्माने एकस्याः स्मारक डाक मुद्रिकायाः विमोचनम् अपि विधास्यति। आचार्यः श्रील प्रभुपादः गौडीयाभियानस्य स्थापनां कृतवान् आसीत्, यस्य उद्देश्यं वैष्णव दर्शनस्य प्रचारं प्रसारं च करणीयम् अस्ति। गौड़ीय मिशन इति अभियानं श्री चैतन्य महाप्रभोः शिक्षाणां प्रसारे महत्वपूर्ण भूमिकां निर्वहति। आविश्वं वैष्णव संप्रदायस्य आध्यात्मिक संपदा संरक्षणाय प्रसाराय च हरे कृष्णा इति अभियानं प्रचाल्यते। सर्वकारेण एयर कंडीशनर इत्यस्य LED लाइट्स इति विद्युत् दीपिकानां च कृते उत्पादन आधारित प्रोत्साहन योजनायाः अन्तर्गतं 64 आवेदकानां 67,700,600 कोटि रूप्यकाणां निवेशाय स्वीकृति प्रदत्तः अस्ति। रिजर्व बैंकेन रेपो मिति इत्येतत् 6.5% पूर्ववत् अपरिवर्तितं स्थापितमस्ति। अद्य निरन्तरं 6 वारं स्वकीय द्वैमासिक मौद्रिक नीत्याः घोषणा कृता अस्ति। रिजर्व बैंकस्य प्रमुखः शशिकान्त दासः अद्य मौद्रिक नीति समित्याः 3 दिवसीयोपवेशने स्वीकृतानां निर्णयानां घोषणां कृतवान्। श्रीदासः प्रोक्तवान् यत् 6 सदस्यानां दलेन रेपो मितिम् अपरिवर्तितं कर्तुम् एकं विरुध्य 5 बहुमतेन मतदानं कृतमस्ति। इति वार्ताः।